मूकपञ्चशती आर्याशतकं श्लोकास् 11 to 20। काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्कपीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केलीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवम् आम्नाय रहस्यम् अन्तरवलम्बे अधिकाञ्ची परमयोगिभिः आदिमपरपीठसीम्निदृश्येन अनुबद्धं मम मानसम् अरुणिमसर्वस्वसम्प्रदायेन अंकितशङ्करदेहाम् अंकुरिततोरोजकङ्कणाश्लेषैः अधिकाञ्ची नित्यतरुणीम् अद्राक्षं काञ्चित् अद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धुजीवकान्तिमुषा मधुरस्मितेन रमते मांसलकुचभारमन्दगमनेन मध्ये काञ्ची मनो मे मनसि च साम्राज्यगर्वबीजेन धरणिमयीं तरणिमयीं पवनमयीं गगनदहनहोतृमयीं अम्बुमयीं इन्दुमयीं अम्बाम् अनुकम्पामादिमामीक्षे लीनस्थितिमुनिहृदये ध्यानस्थिमितं तपस्यदुपकम्पं पीनस्तनभरमीडे मीनध्वजतन्त्रपरमतात्पर्यं श्वेतामन्तरहसिते शातामध्ये च वाङ्मनोतीत सीतालोचनपाते स्फीताकुचसीम्नि शाश्वती माता।